श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च
कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षा फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णा हेरम्बस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षा फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णा हेरम्बस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षा फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णा हेरम्बस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षा फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णा हेरम्बस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षा फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णा हेरम्बस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुः गणाध्यक्षा फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णा हेरम्बस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः।